ओम श्री सुदर्शनाय नमः। ओम सुदर्शनाय विद्महे महाज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात्। आज आप दिव्य सुदर्शन कवच पूरे 5 बार श्रवण करने जा रहे हैं। सुदर्शन कवच एक शक्तिशाली कवच माना जाता है। इस कवच का पाठन करने से, श्रवण करने से समस्त प्रकार की बुरी शक्तियों का शमन होता है, समस्त प्रकार के शत्रु शांत होते हैं, समस्त प्रकार की रोग बाधा शांत होती है और समस्त प्रकार की ग्रह बाधा भी शांत होती है। सुदर्शन चक्र का तेज कोई भी बुरी शक्ति बर्दाश्त नहीं कर पाती और हम सुदर्शन जी के मंत्र हो, चाहे कवच हो या स्त्रोत हो, इनका पाठन करते हैं तो हर तरह की बुरी शक्ति का शमन हो जाता है, हर तरह की नकारात्मक ऊर्जा जलकर राख हो जाती है। चलिए इस दिव्य कवच को श्रवण करते हैं, प्रयास करते हैं कि इस कवच का हम पाठन भी कर पाएं, क्योंकि स्क्रीन पर हमने दिया हुआ है। सुनते रहिए दिव्य सुदर्शन कवच। ओम अस्य श्री सुदर्शन कवच स्तोत्र महामंत्रस्यान्तरयामि भगवन्नारायण ऋषिः अनुष्टुप् छन्दः। श्री सुदर्शन नारसिंहे देवता सहस्रार इति बीजम् सुदर्शन शक्तिः चक्रादिकीलकम्। श्री सुदर्शन नृसिंह प्रीतिपूर्वक मम सर्वारिष्ट निवृत पूर्वकम् सुदर्शन कवच धारणे विनियोगः। ओम सम अचक्राय स्वाहाय अंगुष्ठाभ्यां नमः। ओम हम विचक्राय स्वाहा अर्जनीभ्यां नमः। ओम त्रां सुचक्राय स्वाहा मध्यमाभ्यां नमः। ओम रसूरचक्राय स्वाहा अनामिकाभ्यां नमः। ओम हुं ज्वालाचक्राय स्वाहा करतल करपृष्ठाभ्यां नमः। ओम सम अचक्राय स्वाहा हृदयाय नमः। ओम हम विचक्राय स्वाहा शिरसे स्वाहा। ओम अस्त्रां सुचक्राय स्वाहा शिखायै वसत। ओम रसूरचक्राय स्वाहा कवच हुम। ओम हुं ज्वालाचक्राय स्वाहा नेत्राभ्यां वौषट। ओम फट सुदर्शन चक्राय स्वाहा अस्त्राय फट। ध्यानं शंखचक्रं चापं परशुमिष्टुमसिं शूलपाशाङ्कुशांश्च बिभ्राणं वज्रखेटं हलमुसल गदाकुन्तमृत्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषं ध्याये षट्कोणसन्तं सकलरिपुकुलपाणां संहारचक्रं मस्तकं मे सहस्रार भालं पातु सुदर्शनः। भुवौ मे चक्रराट् पातु नेत्रे द्वे क्रेन्दुलोचनः। हरणौ वेदस्तुतः पातु घ्राणं पातु विभीषणः। महादीप्तः कपोलौ मे ओष्ठौ रुद्रवरप्रदः। दन्तान् पातु जमपन्धो रसानां मम सर्वदा। सर्वविद्यार्णवः पातु हिरम्बागीश्वरो मम। वीरसिंहो मुखं पातु चिबुकं भक्तवत्सलः। सर्वदा पातु कण्ठं मे गम्भीरनिस्वनः। मम स्कन्धयुगं पातु धारामारापहारका बाणासुरभुजारण्य दावाग्निः पातु मे भुजौ। कालनेमी शिरच्छेता पातु मे करपूरद्वयं। करौ दिव्यायुधा पातु नखान् वज्रनखोपम। कुक्षी पातु महासूरः स्तनौ शत्रुनिषूदनः। पातु मे हृदयं भक्त जनानदश्च सर्वदा। सर्वशास्त्रार्थ सद्भूति हेतु पातु दरं मम। भक्षा पातु महाघोरो दैत्यदानवमर्दनः। पाष्णी मे पातु दीनार्तः शरणागत वत्सलः। सर्वदा पृष्ठदेशं मे देवानां भयप्रदः। नाभिं षट्कोणधामा मे पातु घण्टारवः। कटिम् आदिमूलपुमान् पातु गुह्यदेशं निरन्तरं।
निरन्तरम् ऊरू पातु महासूरो जानुनी भीम विक्रमः जङ्घे पातु महावेगो कुल्फौ पातु महाबलः पादौ पातु सदा श्रीदो ब्रह्मदैरभिर्वन्दितः पातु पादतलद्वन्द्वं विश्वाधारो निरन्तरम् मम सुदर्शन सिंहो मे शरीरं पातु सर्वदा सर्वाङ्गं रोमाणि ज्वाला केशः सरक्षतु मम सर्वाङ्ग कान्ति वा कल्पान्ताग्नि समप्रभः अन्तर्बहिश्च मे पातु विश्वात्मा विश्वतो मुखः रक्षाहीनं च यतस्थानं प्रचण्डस्तत्र रक्षतु सर्वतो दिक्षु मे पातु ज्वाला सत परिवृतः त्रिनेमिः पातु मत्प्राणान् भ्रातॄन् पात्वनलयद्युतिः भार्या लक्ष्मी सकः पातु पुत्रान् पातु सुदर्शनः श्रीकरो मे श्रियः पातु बन्धून् पातु बलाधिकः गोपान् चैव पशून् पातु सहस्रारधरः सदा क्षेत्रं विश्वम्भरं पातु मित्रं पात्वघनाशनः दिवारात्रौ च मां पातु अहिर्बुद्धवरप्रदः षोडशो तुङ्गबाहोस्तु पातु मे राजसन्मुखं वैरिविद्ये सङ्घेतु सङ्ग्रामे शत्रुसूदनः आवान्तरा अवाधाश्च त्रासये सर्वकालिकम् आदिव्याधि महाव्याधि मध्यतो पदगणेऽपि च अपमृत्यु महामृत्यु नाशये चक्रनायकः परप्रयुक्तमन्त्राश्च यन्त्रतन्त्रविभुञ्जनः सुदर्शनोऽयमस्माकं दुर्दशादुःखनाशनः सर्वसम्पत्प्रदाता मां चक्रराजो निरन्तरं जपं पातु जगद्वन्द्वो मानसामथयप्रदः प्रमदाश्चास्त्रधामासौ ज्ञानं रक्षतु सर्वदा अणिमादि महैश्वर्य पातु साम्राज्यसिद्धिदः तिर्यग्ज्वालाग्निरूपश्च नष्टराज्यार्थ्यदो मम राज्यं पातु सहस्रार पदातिं पातु वाच्युतः चतुरङ्गबलस्तोमं रक्षतु चक्रभावनः ज्योतिर्मय चक्रराज सर्वान् वरुण रक्षकः अखण्डमण्डितः पातु परचक्रापहारकः त्रिविक्रमश्चक्रराज पातु धैर्यं सदा मम नभो दश दिशव्याप्त कीर्तिः पातु सुदर्शनः आयुर्बलं धृतिं पातु लोकत्रय भयापः सुधामण्डलसंविष्टि मायासञ्च सुशीतलः राजद्वारे सभामध्ये पातु मां चण्डविक्रमः पूर्वे सुदर्शनः पातु आग्नेये पातु चक्रराट् यां मे रथाङ्गकः पातु त्रिनेमिः पातु नैऋते लोकत्रय प्रभाकार ज्वालो रक्षतु पश्चिमे षट्कोणः पातु वायव्ये हास्राराजोत्तरां दिशम् ऐशान्यां चक्रराट् पातु मध्ये भूचक्रधारकः अनन्तादित्यसङ्काशः क्षमान्तरिक्षे च पातु मे सर्वतो दिक्षु मे पातु ज्वाला सहस्रसंवृतः एवं सर्वत्र संरक्षेत् सर्वदा सर्वरूपवान् इति सुदर्शनं दिव्यं कवचं सर्वकादकं सर्वबाधाप्रशमनं सर्वव्याधिविनाशनं सर्वशत्रुक्षयकरं सर्वमङ्गलदायकं त्रिसन्ध्यं पठता नृणां सर्वदा विजयप्रदां सर्वपापप्रशमनं भोगमोक्षैकसाधकं प्रातरुत्थाय यो भक्त्या पठेदेतत्सदा नरः तस्य सर्वेषु कालेषु विघ्नः क्वापि न जायते यक्षराक्षसवेताल भैरवाश्च विनायकाः शाकनी डाकनी ज्येष्ठा निद्रा बालगः दया भूतप्रेतपिशाचाद्य अन्ये दुष्टग्रहाः अपि
कवचस्यास जप्तारं दृष्टमात्रेण तेऽखिला पलायन्ते यथा नागाः पक्षिराजस्य दर्शनात् अस्यायुतं पुरश्चार्य दशांशं तिलतर्पणं हवनं तद्दशांशेन तर्पणं गन्धवारिणा पुष्पाञ्जलिर्दशांशं च मिष्टान्नं साघ्रप्लुतं चतुर्विंशद्विजा भोज्य वैष्णवा वेदपारगा पञ्चसंस्कारसम्पन्नास्तथा कार्याणि साधयेत् विन्यस्सङ्गोत्थितं धीरो युद्धार्थयोऽभिगच्छति रणे जित्वाखिलान् शत्रु न विजयी भवति ध्रुवं मन्त्रिताम्बूत्रिवारं वा पिबेत् सप्तदिनावधि व्याधयः प्रविनश्यन्ति सकलाकुच्छिसम्भवाः मुखप्रक्षालनान्नेत्र नासिकारोगनाशनं भीतानामभिषेकं च महाभयनिवारणं सप्ताभिमन्थितानेन तुलसीमूले मृत्तिका लेपनान्नश्यन्ति ते रोगा सद्यकुष्ठादयोऽखिला ललाटे तिलकं नृणां मोहनं सर्वस्य परेषां मन्त्रयन्त्राणि तन्त्राणिमपि नाशके अलिसर्पादिसर्वेषां विशापहरणं परं सौवर्णे राजते वापि भूर्जे ताम्रादिकोऽपि वा लिखित्वा त्वर्चयेद् भक्त्या सह श्रीमान् भवति ध्रुवं बहुना किमिनोक्तेन यद्यत् वाञ्छिति यो नरः सकलं प्राप्नुयादस्य कवचस्य प्रसादतः। ॐ श्री सुदर्शनाय नमः। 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 शङ्खचक्रं चापं परशुमिष्टुमसिं शूलपाशाङ्कुशांश्च बिभ्राणं वज्रखेटं हलमुसलगदाकुन्तमृत्युग्रदल्टं ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषं ध्याये षट्कोणसन्तं सकलरिपुकुलपाणान् संहारचक्रं मस्तकं मे सहस्रार भालं पातु सुदर्शनः भुवौ मे चक्रराट् पातु नेत्रे क्रेन्दुलोचनः हरणौ वेदैस्तुतः पातु घ्राणं पातु विभीषणः महादीप्तः कपोलौ मे ओष्ठौ रुद्रवरप्रदः दन्तान् पातु जमबन्धो रसानां मम सर्वदा सर्वविद्यार्णवः पातु हिरम्बागीश्वरो मम वीरसिंहो मुखं पातु चिबुकं भक्तवत्सलः सर्वदा पातु कण्ठं मे गम्भीरनिस्वनः मम स्कन्धयुगं पातु धारामारापहारका बाणासुरभुजारण्य दावाग्निः पातु मे भुजौ कालनेमि शिरच्छेता पातु मे करपूरद्वयं करौ दिव्यायुधा पातु नखान् वज्रनखोपम कुक्षी पातु महासूरः स्तनौ शत्रुनिषूदनः पातु मे हृदयं भक्तो जनानदश्च सर्वदा सर्वशास्त्रार्थ सद्भूति हेतु पातु दरं मम बच्चा पातु महाघोरो दैत्यदानवमर्दनः पाष्णी मे पातु दीनार्तः शरणागतवत्सलः सर्वदा पृष्ठदेशं मे देवानां भयप्रदः नाभिं षट्कोणधामा मे पातु घण्टारवः कटिम् आदिमूलपुमान् पातु गुह्यदेशं निरन्तरम् ऊरू पातु महासूरो जानुनी भीम विक्रमः जङ्घे पातु महावेगो उल्फौ पातु महाबलः पादौ पातु सदा श्रीदो ब्रह्मदैरभिर्बन्दितः पातु पादतलद्वन्द्वं विश्वाधारो निरन्तरम् मम सुदर्शन सिंहो मे शरीरं पातु सर्वदा सर्वाङ्गं रोमाणि ज्वाला केशः सरक्षतु मम सर्वाङ्ग कान्ति वा कल्पान्ताग्निसमप्रभः अन्तर्बहिश्च मे पातु विश्वात्मा विश्वतो मुखः रक्षाहीनं च यतस्थानं प्रचण्डस्तत्र रक्षतु सर्वतो दिक्षु मे पातु ज्वालासत परिवृतः त्रिनेमिः पातु मत्प्राणान् भ्रातॄन् पात्वनलयद्युतिः भार्या लक्ष्मी सकः पातु
पुत्रान् पातु सुदर्शनः श्रीकरो मे श्रियः पातु बन्धून् पातु बलाधिकः गोपान् चैव पशून् पातु सहस्रारधरः सदा क्षेत्रं विश्वम्भरं पातु मित्रं पात्वघनाशनः दिवारात्रौ च मां पातु अहिर्बुद्धिवरप्रदः षोडशो तुङ्गबाहोस्तु पातु मे राजसन्मुखं वैरिविद्ये सङ्घेतु सङ्ग्रामे शत्रुसूदनः आवान्तरा अवाधाश्च त्रासये सर्वकालिकम् आदिव्याधि महाव्याधि मध्यतो पदगणेऽपि च अपमृत्यु महामृत्यु नाशये चक्रनायकः परप्रयुक्तमन्त्राश्च यन्त्रतन्त्रविभुञ्जनः सुदर्शनोऽयमस्माकं दुर्दशादुःखनाशनः सर्वसम्पत्प्रदाता मां चक्रराजो निरन्तरं जपं पातु जगद्वन्द्वो मानसामथयप्रदः प्रमदाश्चास्त्रधामासौ ज्ञानं रक्षतु सर्वदा अणिमादिमहैश्वर्य पातु साम्राज्यसिद्धिदः तिर्यग्ज्वालाग्निरूपश्च नष्टराज्यार्थ्यदो मम राज्यं पातु सहस्रार पदातिं पातु वाच्युतः चतुरङ्गबलस्तोमं रक्षतु चक्रभावनः ज्योतिर्मय चक्रराज सर्वान् वरुण रक्षकः अखण्डमण्डितः पातु परचक्रापहारकः त्रिविक्रमश्चक्रराज पातु धैर्यं सदा मम नभो दश दिशव्याप्त कीर्तिः पातु सुदर्शनः आयुर्बलं धृतिं पातु लोकत्रय भयापः सुधामण्डलसंविष्टि मायासञ्च सुशीतलः राजद्वारे सभामध्ये पातु मां चण्डविक्रमः पूर्वेषु दर्शनः पातु आग्नेये पातु चक्रराट् यामे रथाङ्गकः पातु त्रिनेमिः पातु नैऋते लोकत्रय प्रभाकार ज्वालो रक्षतु पश्चिमे षट्कोणः पातु वायव्ये हास्राराजोत्तरां दिशम् ऐशान्यां चक्रराट् पातु मध्ये भूचक्रधारकः अनन्तादित्यसङ्काशः क्षमान्तरिक्षे च पातु मे सर्वतो दिक्षु मे पातु ज्वालासाहस्रसंवृतः एवं सर्वत्र संरक्षेत् सर्वदा सर्वरूपवान् इति सुदर्शनं दिव्यं कवचं सर्वकादकं सर्वबाधाप्रशमनं सर्वव्याधिविनाशनं सर्वशत्रुक्षयकरं सर्वमङ्गलदायकं त्रिसन्ध्यं पठताननां सर्वदा विजयप्रदां सर्वपापप्रशमनं भोगमोक्षैकसाधकं प्रातरुत्थाय यो भक्त्या पठेदेतत्सदा नरः तस्य सर्वेषु कालेषु विघ्ना क्वापि न जायते यक्षराक्षसवेताल भैरवाश्च विनायकाः शाकनी डाकनी ज्येष्ठा निद्रा बालग्रहादया भूतप्रेतपिशाचाद्य अन्ये दुष्टग्रहा अपि कवचस्यास जप्तारं दृष्टमात्रेण तेऽखिला पलायन्ते यथा नागाः पक्षिराजस्य दर्शनात् अस्यायुतं पुरश्चार्य दशांशं तिलतर्पणं हवनं तद्दशांशेन तर्पणं गन्धवारिणा पुष्पाञ्जलिर्दशांशं च मिष्टान्नं साघ्रप्लुतं चतुर्विंशद्विजा भोज्य वैष्णवा वेदपारगा पञ्चसंस्कारसम्पन्नास्तथा कार्याणि साधयेत् विन्यस्सङ्गोत्थितं धीरो युद्धार्थयो विगच्छति रणे जित्वाखिलान् शत्रु न विजयी भवति ध्रुवं मन्त्रिताम्बूत्रिवारं वा पिबेत् सप्तदिनावधि व्याधयः प्रविनश्यन्ति सकलाकुच्छिसम्भवाः मुखप्रक्षालनान्नेत्र नासिकारोगनाशनं भीतानामभिषेकं च महाभयनिवारणं सप्ताभिमन्थितानेन तुलसीमूलमृत्तिका
लेपनान्नस्यन्ति ते रोगा सद्य कुष्ठादयोऽखिला ललाटे तिलकं नृणां मोहनं सर्वस्य परेषां मन्त्रयन्त्राणि तन्त्राणिमपि नाशकृ अलिसर्पादि सर्वेषां विशापहरणं परं सौवर्णे राजते वापि भूर्जे ताम्रादिकोऽपि वा लिखित्वा त्वर्चयेद् भक्त्या सह श्रीमान् भवति ध्रुवं बहुना किमिनोक्तेन यद्यत् वाञ्छितो नरः सकलं प्राप्नुयादस्य कवचस्य प्रसादतः। ॐ श्री सुदर्शनाय नमः। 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 शङ्खचक्रं चापं परशुमिष्टुमसिं शूलपाशाङ्कुशांश्च बिभ्राणं वज्रखेटं हलमुसलगदाकुन्तमृत्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषं ध्याये षट्कोणसंस्थं सकलरिपुकुलपाणां संहारचक्रं मस्तकं मे सहस्रार भालं पातु सुदर्शनः भुवौ मे चक्रराट् पातु नेत्रे क्रेन्दुलोचनः हरणौ वेदैस्तुतः पातु घ्राणं पातु विभीषणः महादीप्तः कपोलौ मे ओष्ठौ रुद्रवरप्रदः दन्तान् पातु जमबन्धो रसानां मम सर्वदा सर्वविद्यार्णवः पातु हिरम्बागीश्वरो मम वीरसिंहो मुखं पातु चिबुकं भक्तवत्सलः सर्वदा पातु कण्ठं मे गम्भीरनिस्वनः मम स्कन्धयुगं पातु धारामारापहारका बाणासुरभुजारण्य दावाग्निः पातु मे भुजौ कालनेमि शिरच्छेता पातु मे करपूरद्वयं करौ दिव्यायुधा पातु नखान् वज्रनखोपम कुक्षी पातु महासूरः स्तनौ शत्रुनिषूदनः पातु मे हृदयं भक्तो जनानदश्च सर्वदा सर्वशास्त्रार्थ सद्भूति हेतु पातु दरं मम बच्चा पातु महाघोरो दैत्यदानवमर्दनः पाष्णी मे पातु दीनार्तः शरणागतवत्सलः सर्वदा पृष्ठदेशं मे देवानां भयप्रदः नाभिं षट्कोणधामा मे पातु घण्टारवः कटिम् आदिमूलपुमान् पातु गुह्यदेशं निरन्तरम् ऊरू पातु महासूरो जानुनी भीम विक्रमः जङ्घे पातु महावेगो उल्फौ पातु महाबलः पादौ पातु सदा श्रीदो ब्रह्मदैरभिर्वन्दितः पातु पादतलद्वन्द्वं विश्वाधारो निरन्तरम् मम सुदर्शन सिंहो मे शरीरं पातु सर्वदा सर्वाङ्गं रोमाणि ज्वाला केशः सरच्छतु मम सर्वाङ्ग कान्ति वा कल्पान्ताग्निसमप्रभः अन्तर्बहिश्च मे पातु विश्वात्मा विश्वतो मुखः रक्षाहीनं च यतस्थानं प्रचण्डस्तत्र रक्षतु सर्वतो दिक्षु मे पातु ज्वालासत परिवृतः त्रिनेमिः पातु मत्प्राणान् भ्रातॄन् पात्वनलयद्युतिः भार्या लक्ष्मी सकः पातु पुत्रान् पातु सुदर्शनः श्रीकरो मे श्रियः पातु बन्धून् पातु बलाधिकः गोपान् चैव पशून् पातु सहस्रारधर सदा क्षेत्रं विश्वम्भरं पातु मित्रं पात्वघनाशनः दिवारात्रौ च मां पातु अहिर्बुद्रवरप्रदः षोडशो तुङ्गबाहोस्तु पातु मे राजसन्मुखं वैरिविद्ये सङ्घेतु सङ्ग्रामे शत्रुसूदनः आवान्तरा अवाधाश्च त्रासये सर्वकालिकम् आदिव्याधि महाव्याधि मध्यतो पदगणेऽपि च अपमृत्यु महामृत्यु
नासये चक्रनायकः परप्रयुक्तमन्त्राश्च यन्त्रतन्त्रविभुञ्जनः सुदर्शनोऽयमस्माकं दुर्दशादुःखनाशनः सर्वसम्पत्प्रदाता मां चक्रराजो निरन्तरं जपं पातु जगद्वन्द्वो मानसामथयप्रदः प्रमदाश्चास्त्रधामासौ ज्ञानं रक्षतु सर्वदा अणिमादिमहैश्वर्य पातु साम्राज्यसिद्धिदः तिर्यग्ज्वालाग्निरूपश्च नष्टराज्यार्थ्यदो मम राज्यं पातु सहस्रार पदातिं पातु वाच्युतः चतुरङ्गबलस्तोमं रक्षतु चक्रभावनः ज्योतिर्मय चक्रराज सर्वान् वरुण रक्षकः अखण्डमण्डितः पातु परचक्रापहारकः त्रिविक्रमश्चक्रराज पातु धैर्यं सदा मम नभो दश दिशव्याप्त कीर्तिः पातु सुदर्शनः आयुर्बलं धृतिं पातु लोकत्रय भयापः सुधामण्डलसंविष्टि मायासञ्च सुशीतलः राजद्वारे सभामध्ये पातु मां चण्डविक्रमः पूर्वेषु दर्शनः पातु आग्नेये पातु चक्रराट् यामे रथाङ्गकः पातु त्रिनेमिः पातु नैऋते लोकत्रय प्रभाकार ज्वालो रक्षतु पश्चिमे षट्कोणः पातु वायव्ये हास्राराजोत्तरां दिशम् ऐशान्यां चक्रराट् पातु मध्ये भूचक्रधारकः अनन्तादित्यसङ्काशः क्षमान्तरिक्षे च पातु मे सर्वतो दिक्षु मे पातु ज्वालासाहस्रसंवृतः एवं सर्वत्र संरक्षेत् सर्वदा सर्वरूपवान् इति सुदर्शनं दिव्यं कवचं सर्वकादकं सर्वबाधाप्रशमनं सर्वव्याधिविनाशनं सर्वशत्रुक्षयकरं सर्वमङ्गलदायकं त्रिसन्ध्यं पठताननां सर्वदा विजयप्रदां सर्वपापप्रशमनं भोगमोक्षैकसाधकं प्रातरुत्थाय यो भक्त्या पठेदेतत्सदा नरः तस्य सर्वेषु कालेषु विघ्ना क्वापि न जायते यक्षराक्षसवेताल भैरवाश्च विनायकाः शाकनी डाकनी ज्येष्ठा निद्रा बालग्रहादया भूतप्रेतपिशाचाद्य अन्ये दुष्टग्रहा अपि कवचस्यास जप्तारं दृष्टमात्रेण तेऽखिला पलायन्ते यथा नागाः पक्षिराजस्य दर्शनात् अस्यायुतं पुरश्चार्य दशांशं तिलतर्पणं हवनं तद्दशांशेन तर्पणं गन्धवारिणा पुष्पाञ्जलिर्दशांशं च मिष्टान्नं साघ्रप्लुतं चतुर्विंशद्विजा भोज्य वैष्णवा वेदपारगा पञ्चसंस्कारसम्पन्नास्तथा कार्याणि साधयेत् विन्यस्सङ्गोत्थितं धीरो युद्धार्थयो विगच्छति रणे जित्वाखिलान् शत्रु न विजयी भवति ध्रुवं मन्त्रिताम्बूत्रिवारं वा पिबेत् सप्तदिनावधि व्याधयः प्रविनश्यन्ति सकलाकुच्छिसम्भवाः मुखप्रक्षालनान्नेत्र नासिकारोगनाशनं भीतानामभिषेकं च महाभयनिवारणं सप्ताभिमन्थितानेन तुलसीमूलमृत्तिका लेपनान्नश्यन्ति ते रोगा सद्यकुष्ठादयोऽखिला ललाटे तिलकं नृणां मोहनं सर्वस्य परेषां मन्त्रयन्त्राणि तन्त्राणीमपि नाशकृ अलिसर्पादि सर्वेषां विशापहरणं परं सौवर्णे राजते वापि भूर्जे ताम्रादिकोऽपि वा लिखित्वा त्वर्चयेद् भक्त्या सह श्रीमान् भवति ध्रुवं बहुना किमिनोक्तेन यद्यत् वाञ्छितो नरः सकलं प्राप्नुयादस्य कवचस्य प्रसादतः। ॐ श्री सुदर्शनाय नमः। ॐ श्री सुदर्शनाय नमः। ॐ श्री सुदर्शनाय नमः। ॐ श्री सुदर्शनाय नमः। ॐ श्री सुदर्शनाय
सुदर्शनाय नमः ॐ श्री सुदर्शनाय नमः शङ्खचक्रं चापं परशुमिष्टुमसिं शूलपाशाङ्कुशांश्च बिभ्राणं वज्रखेटं हलमुसलगदाकुन्तमृत्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषं ध्याये षट्कोणसंस्थं सकलरिपुकुलपाणां संहारचक्रं मस्तकं मे सहस्रार भालं पातु सुदर्शनः भुवौ मे चक्रराट् पातु नेत्रे क्रेन्दुलोचनः हरणौ वेदैस्तुतः पातु घ्राणं पातु विभीषणः महादीप्तः कपोलौ मे ओष्ठौ रुद्रवरप्रदः दन्तान् पातु जमबन्धो रसानां मम सर्वदा सर्वविद्यार्णवः पातु हिरम्बागीश्वरो मम वीरसिंहो मुखं पातु चिबुकं भक्तवत्सलः सर्वदा पातु कण्ठं मे गम्भीरनिस्वनः मम स्कन्धयुगं पातु धारामारापहारका बाणासुरभुजारण्य दावाग्निः पातु मे भुजौ कालनेमि शिरच्छेता पातु मे करपूरद्वयं करौ दिव्यायुधा पातु नखान् वज्रनखोपम कुक्षी पातु महासूरः स्तनौ शत्रुनिषूदनः पातु मे हृदयं भक्तो जनानदश्च सर्वदा सर्वशास्त्रार्थ सद्भूति हेतु पातु दरं मम भक्षा पातु महाघोरो दैत्यदानवमर्दनः पाष्णी मे पातु दीनार्तः शरणागतवत्सलः सर्वदा पृष्ठदेशं मे देवानां भयप्रदः नाभिं षट्कोणधामा मे पातु घण्टारवः कटिम् आदिमूलपुमान् पातु गुह्यदेशं निरन्तरम् ऊरू पातु महासूरो जानुनी भीम विक्रमः जङ्घे पातु महावेगो उल्फौ पातु महाबलः पादौ पातु सदा श्रीदो ब्रह्मदैरभिर्बन्दितः पातु पादतलद्वन्द्वं विश्वाधारो निरन्तरम् मम सुदर्शन सिंहो मे शरीरं पातु सर्वदा सर्वाङ्गं रोमाणि ज्वाला केशः सरच्छतु मम सर्वाङ्ग कान्तिवा कल्पान्ताग्निसमप्रभः अन्तर्बहिश्च मे पातु विश्वात्मा विश्वतो मुखः रक्षाहीनं च यतस्थानं प्रचण्डस्तत्र रक्षतु सर्वतो दिक्षु मे पातु ज्वालासत परिवृतः त्रिनेमिः पातु मत्प्राणान् भ्रातॄन् पात्वनलयद्युतिः भार्या लक्ष्मी सकः पातु पुत्रान् पातु सुदर्शनः श्रीकरो मे श्रियः पातु बन्धून् पातु बलाधिकः गोपान् चैव पशून् पातु सहस्रारधर सदा क्षेत्रं विश्वम्भरं पातु मित्रं पात्वघनाशनः दिवारात्रौ च मां पातु अहिर्बुद्रवरप्रदः षोडशो तुङ्गबाहोस्तु पातु मे राजसन्मुखं भैर्विद्ये सङ्घेतु सङ्ग्रामे शत्रुसूदनः आवान्तरा अवाधाश्च त्रासये सर्वकालिकम् आदिव्याधि महाव्याधि मध्यतो पदगणेऽपि च अपमृत्यु महामृत्यु नाशये चक्रनायकः परप्रयुक्तमन्त्राश्च यन्त्रतन्त्रविभुञ्जनः सुदर्शनोऽयमस्माकं दुर्दशादुःखनाशनः सर्वसम्पत्प्रदाता मां चक्रराजो निरन्तरं जपं पातु जगद्वन्द्वो मानसामथयप्रदः प्रमदाश्चास्त्रधामासौ ज्ञानं रक्षतु सर्वदा अणिमादि महैश्वर्य पातु साम्राज्यसिद्धिदः तिर्यग्ज्वालाग्निरूपश्च नष्टराज्यार्थ्यदो मम राज्यं पातु सहस्रार पदातिं पातु वाच्युतः चतुरङ्गबलस्तोमं रक्षतु चक्रभावनः ज्योतिर्मय चक्रराज सर्वान् वरुण रक्षतः अखण्डमण्डितः पातु परचक्रापहारकः त्रिविक्रमश्च
चक्रराज पातु धैर्यं सदा मम नभो दश दिशव्याप्त कीर्तिः पातु सुदर्शनः आयुर्बलं धृतिं पातु लोकत्रय भयापः सुधामण्डल संविष्टि माया सञ्च सुशीतलः राजद्वारे सभा मध्ये पातु मां चण्डविक्रमः पूर्वेषु दर्शनः पातु आग्नेये पातु चक्रराट् यां मे रथाङ्गकः पातु त्रिनेमिः पातु नैऋते लोकत्रय प्रभाकार ज्वालो रक्षतु पश्चिमे षट्कोणः पातु वायव्ये हास्राराजोत्तरां दिशम् ऐशान्यां चक्रराट् पातु मध्ये भूचक्रधारकः अनन्तादित्य संकाशः क्षमान्तरिक्षे च पातु मे सर्वतो दिक्षु मे पातु ज्वाला सहस्र संवृतः एवं सर्वत्र संरक्षेत् सर्वदा सर्वरूपवान् इति सुदर्शनं दिव्यं कवचं सर्वकादकं सर्वबाधा प्रशमनं सर्वव्याधि विनाशनं सर्वशत्रुक्षयकरं सर्वमङ्गलदायकं त्रिसन्ध्यं पठताननां सर्वदा विजयप्रदां सर्वपापप्रशमनं भोगमोक्षैकसाधकं प्रातरुत्थाय यो भक्त्या पठेदेतः सदा नरः तस्य सर्वेषु कालेषु विघ्ना क्वापि न जायते यक्षराक्षसवेताल भैरवाच विनायकाः शाकनी डाकनी ज्येष्ठा निद्रा बालग्रहादया भूतप्रेत पिशाचाद्य अन्ये दुष्टग्रहा अपि कवचस्यास जप्तारं दृष्टमात्रेण तेऽखिला पलायन्ते यथा नागाः पक्षिराजस्य दर्शनात् अस्यायुतं पुरश्चार्य दशांशं तिलतर्पणं हवनं तद्दशांशेन तर्पणं गन्धवारिणा पुष्पाञ्जलिर्दशांशं च मिष्टान्नं साघ्रप्लुतं चतुर्विंशद्विजा भोज्य वैष्णवा वेदपारगा पञ्चसंस्कार सम्पन्नास्तथा कार्याणि साधयेत् विन्यस्सङ्गोत्थितं धीरो युद्धार्थयो विगच्छति रणे जित्वाखिलान् शत्रु न विजयी भवति ध्रुवं मन्त्रिताम्बूत्रिवारं वा पिबेत् सप्तदिनावधि व्याधयः प्रविनश्यन्ति सकलाकुच्छिसम्भवाः मुखप्रक्षालनान्नेत्र नासिकारोगनाशनं भीतानामभिषेकं च महाभयनिवारणं सप्ताभिमन्थितानेन तुलसीमूलमृत्तिका लेपनान्नश्यन्ति ते रोगा सद्यकुष्ठादयोऽखिला ललाटे तिलकन्द्रणां मोहनं सर्वस्य परेषां मन्त्रयन्त्राणि तन्त्राणीमपि नाशके अलिसर्पादि सर्वेषां विशापहरणं परं सौवर्णे राजते वापि भूर्जे ताम्रादिकोऽपि वा लिखित्वा त्वर्चयेद् भक्त्या सह श्रीमान् भवति ध्रुवं बहुना किमिनोक्तेन यद्यत् वाञ्छितो नरः सकलं प्राप्नुयादस्य कवचस्य प्रसादतः। ॐ श्री सुदर्शनाय नमः। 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 शङ्खचक्रं चापं परशुमिष्टुमसिं शूलपाशाङ्कुशांश्च बिभ्राणं वज्रखेटं हलमुसलगदाकुन्तमृत्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयूरभूषं ध्याये षट्कोणसंस्थं सकलरिपुकुलपाणां संहारचक्रं मस्तकं मे सहस्रारभालं पातु सुदर्शनः भुवौ मे चक्रराट् पातु नेत्रे
क्रेन्दुलोचनः हरणौ वेदैस्तुतः पातु घ्राणं पातु विभीषणः महादीप्तः कपोलौ मे ओष्ठौ रुद्रवरप्रदः दन्तान् पातु जमपन्दो रसानां मम सर्वदा सर्वविद्यार्णवः पातु हिरम्बागीश्वरो मम वीरसिंहो मुखं पातु चिबुकं भक्तवत्सलः सर्वदा पातु कण्ठं मे गम्भीरनिस्वनः मम स्कन्धयुगं पातु धारामारापहारका बाणासुरभुजारण्य दावाग्निः पातु मे भुजौ कालनेमी शिरच्छेता पातु मे करपूरद्वयं करौ दिव्यायुधा पातु नखान् वज्रनखोपम कुक्षी पातु महासूरः स्तनौ शत्रुनिषूदनः पातु मे हृदयं भक्तो जनानदश्च सर्वदा सर्वशास्त्रार्थ सद्भूति हेतु पातु दरं मम भक्षा पातु महाघोरो दैत्यदानवमर्दनः पाष्णी मे पातु दीनार्तः शरणागतवत्सलः सर्वदा पृष्ठदेशं मे देवानां भयप्रदः नाभिं षट्कोणधामा मे पातु घण्टारवः कटिम् आदिमूलपुमान् पातु गुह्यदेशं निरन्तरम् ऊरू पातु महासूरो जानुनी भीमविक्रमः जङ्घे पातु महावेगो उल्फौ पातु महाबलः पादौ पातु सदा श्रीदो ब्रह्मदैरभिर्वन्दितः पातु पादतलद्वन्द्वं विश्वाधारो निरन्तरम् मम सुदर्शन सिंहो मे शरीरं पातु सर्वदा सर्वाङ्गं रोमाणि ज्वाला केशः सरच्छतु मम सर्वाङ्ग कान्ति वा कल्पान्ताग्निसमप्रभः अन्तर्बहिश्च मे पातु विश्वात्मा विश्वतो मुखः रक्षाहीनं च यतस्थानं प्रचण्डस्तत्र रक्षतु सर्वतो दिक्षु मे पातु ज्वालासत परिवृतः त्रिनेमिः पातु मत्प्राणान् भ्रातॄन् पात्वनलयद्युतिः भार्या लक्ष्मी सकः पातु पुत्रान् पातु सुदर्शनः श्रीकरो मे श्रियः पातु बन्धून् पातु बलाधिकः गोपान् चैव पशून् पातु सहस्रारधरः सदा क्षेत्रं विश्वम्भरं पातु मित्रं पात्वघनाशनः दिवारात्रौ च मां पातु अहिर्बुद्धिवरप्रदः षोडशो तुङ्गबाहोस्तु पातु मे राजसन्मुखं वैरिविद्ये सङ्घेतु सङ्ग्रामे शत्रुसूदनः आवान्तरा अवाधाश्च त्रासये सर्वकालिकम् आदिव्याधि महाव्याधि मध्यतो पदगणेऽपि च अपमृत्यु महामृत्यु नाशये चक्रनायकः परप्रयुक्तमन्त्राश्च यन्त्रतन्त्रविभुञ्जनः सुदर्शनोऽयमस्माकं दुर्दशादुःखनाशनः सर्वसम्पत्प्रदाता मां चक्रराजो निरन्तरं जपं पातु जगद्वन्द्वो मानसामक्षयप्रदः प्रमदाश्चास्त्रधामासौ ज्ञानं रक्षतु सर्वदा अणिमादि महैश्वर्य पातु साम्राज्यसिद्धिदः तिर्यग्ज्वालाग्निरूपश्च नष्टराज्यार्थ्यदो मम राज्यं पातु सहस्रार पदातिं पातु वाच्युतः चतुरङ्गबलस्तोमं रक्षतु चक्रभावनः ज्योतिर्मय चक्रराज सर्वान् वरुण रक्षतः अखण्डमण्डितः पातु परचक्रापहारकः त्रिविक्रमश्चक्रराज पातु धैर्यं सदा मम नभो दश दिशव्याप्त कीर्तिः पातु सुदर्शनः आयुर्बलं धृतिं पातु लोकत्रय भयापः सुधामण्डलसंविष्टि मायासञ्च सुशीतलः राजद्वारे सभामध्ये पातु मां चण्डविक्रमः
विक्रमः पूर्वेषु दर्शनः पातु आग्नेये पातु चक्रराट् यामे रथाङ्गकः पातु त्रिनेमिः पातु नैऋते लोकत्रय प्रभाकार ज्वालो रक्षतु पश्चिमे षट्कोणः पातु वायव्ये हास्राराजोत्तरां दिशम् ऐशान्यां चक्रराट् पातु मध्ये भूचक्रधारकः अनन्तादित्यसङ्काशः क्षमान्तरिक्षे च पातु मे सर्वतो दिक्षु मे पातु ज्वाला सहस्रसंवृतः एवं सर्वत्र संरक्षेत् सर्वदा सर्वरूपवान् इति सुदर्शनं दिव्यं कवचं सर्वकादकं सर्वबाधाप्रशमनं सर्वव्याधिविनाशनं सर्वशत्रुक्षयकरं सर्वमङ्गलदायकं त्रिसन्ध्यं पठताननां सर्वदा विजयप्रदां सर्वपापप्रशमनं भोगमोक्षैकसाधकं प्रातरुत्थाय यो भक्त्या पठेदेतत् सदा नरः तस्य सर्वेषु कालेषु विघ्ना क्वापि न जायते यक्षराक्षसवेताल भैरवाश्च विनायकाः शाकनी डाकनी ज्येष्ठा निद्रा बालग्रहादया भूतप्रेतपिशाचाद्य अन्ये दुष्टग्रहा अपि कवचस्यास जप्तारं दृष्टमात्रेण तेऽखिला पलायन्ते यथा नागाः पक्षिराजस्य दर्शनात् अस्यायुतं पुरश्चार्य दशांशं तिलतर्पणं हवनं तद्दशांशेन तर्पणं गन्धवारिणा पुष्पाञ्जलिर्दशांशं च मिष्टान्नं साघ्रप्लुतं चतुर्विंशद्विजा भोज्य वैष्णवा वेदपारगा पञ्चसंस्कारसम्पन्नास्तथा कार्याणि साधयेत् विन्यस्सङ्गोत्थितं धीरो युद्धार्थयो विगच्छति रणे जित्वाखिलान् शत्रु न विजयी भवति ध्रुवं मन्त्रिताम्बूत्रिवारं वा पिबेत् सप्तदिनावधि व्याधयः प्रविनश्यन्ति सकलाकुच्छिसम्भवाः मुखप्रक्षालनान्नेत्र नासिकारोगनाशनं भीतानामभिषेकं च महाभयनिवारणं सप्ताभिमन्थितानेन तुलसीमूलमृत्तिका लेपनान्नश्यन्ति ते रोगा सद्यकुष्ठादयोऽखिला ललाटे तिलकं नृणां मोहनं सर्वस्य परेषां मन्त्रयन्त्राणि तन्त्राणीमपि नाशके अलिसर्पादि सर्वेषां विशापहरणं परं सौवर्णे राजते वापि भूर्जे ताम्रादिकोऽपि वा लिखित्वा त्वर्चयेद् भक्त्या सह श्रीमान् भवति ध्रुवं बहुना किमिनोक्तेन यद्यत् वाञ्छितो नरः सकलं प्राप्नुयादस्य कवचस्य प्रसादतः। ॐ श्री सुदर्शनाय नमः। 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 ॐ श्री सुदर्शनाय नमः।